नक्षत्रध्वज रागपदा कालं योगमार्गं मेरम् अप्रदक्षिणे गुरुवारं किरीटं गादिनं मध्ये उत्तरवादानं ग्रहं लेवो इतस्मिन् राहु नैऋतिग्भागे राहु गणमावाहयामि स्थापयामि पूजयामि यजमानस्य राहु ग्रह दुष्टस्थानं निवृत्तिरस्तु तथास्तु मल्ली लुंगी मज्जिग అనుకో मम केतु हरिष्ठेतु संप्राप्ते केतु पूजांश कारयेत् केतु ज्ञानं మమ కనీసం మధ్యలో కూడా నాకు లుంగి దొరుకుతుంది నేను చెప్పాలి కరెక్ట్ చదవాలి మమ కేతు అరిష్టేతు సంప్రాప్తే కేతు పూజాంచే తారే కేతు జ్ఞానం విరక్షయామి మమ అజ్ఞాన పీడోప శాంతయే ओम केतम कृतवन्न केतवे अपेजुमर अपेजेतम वृषद्वजायता ओम भूर्भुवस्वः केतुग्रहे आगत्य केतु ग्रहं चित्रवर्णं चित्रगन्धं चित्रपुष्पं चित्रमाल्याम्बरं चित्रक्षेत्रध्वज रथपताकायुधं निर्माणम् अप्रदक्षिणे गुरुवारं किरीटं मृगादीनं प्रत्ये उत्तर परिवारवेदं ग्रहमण्डले प्रविष्टस्मिन् सदने दूरे ग्रहस्य वायुविद्धाने भुजागारमण्डले केतुगणमावाहयामि स्थापयामि पूजयामि जमानत्य केतुग्रह दुष्टस्थाननिवृत्तिरस्तु तथास्तु अनेन अस्य मल्ली अक्षतలు మాత్రం పట్టుకోండి పూల అవసరం లేదు आदित्याय सोमाय मंगल बुधाय च गुरु शुक्र शनिभ्यश्च राहवे केतवे नमः महात्यायामि जानन्दोपयामि आवाहयामि आनन्दोपयामि पादयोगाध्यान्तोपयामि अर्थेयन्तिम्रोपयामि मुखे आगमें प्रत्यावजारिकस्थानम् आभोष्ठामि भूस्थानम् ऊर्जाग्रा महिरणा निक्षेयोवश्वरमोर्धा तस्य पस्पु योवश्वरमोर्धा तस्य भागे नरहां उदे पस्पु ओम अस्या आदित्य नमस्कार देवताभ्यो स्नानान्तर्प्या गन्धान्तर्प्या गन्धानुग्रहपुष्पागर्भप्या ओम सूर्याय नमः चन्द्राय नमः मंगलाय नमः ओम बुधवे नमः बृहस्पतये नमः शुक्राय नमः शनीश्वराय ओम राहवे नमः केतवे नमः आदित्याय नमः देवताभ्यो नमः ओम इंद्राय नमः ओम अग्निये नमः ओम यमाय नमः ओम नैऋते नमः ओम वरुणाय नमः ओम वायुवे नमः ओम कुबेराय नमः ओम ईशान्याय नमः आदित्याय नमः देवताभ्यो नमः नानायोगस्य आदित्याय नवग्रह सहित अष्टदिक्पालक देवताभ्यो नमः नमस्कारान् समर्पयामि ओम प्राणाय నేను తీసిస్తాను పెట్టట్లేదు మట్టి పండు ఎట్లా ఇట్లా మామూలు గిట్ట తీయాలి ఎప్పుడు కానీ ఓకే ओम प्राणाय स्वाहा अपानाय स्वाहा अव्यानाय स्वाहा उधानाय स्वाहा असमानाय स्वाहा ब्रह्मणे स्वाहा मध्ये मध्ये पानयामि प्रक्षालयामि उदक पानं प्रक्षालयामि हस्तो प्रक्षालयामि पाद प्रक्षालयामि यजमानस्य आदित्यादि नवग्रह दोषपीड परिहारो अस्तु तथास्तु అమ్మని రమ్మని కాదురా అమ్మనా ఏ పని చేస్తలేదమ్మా ఇది ఏం చెప్తుంది చెప్తా